श्री महाकाल कवचम्। ओम ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रींकारकं प्रतीच्यां बीजद्वय स्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रींकारकं कंठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रींकारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रिय समूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ओम ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रींकारकं प्रतीच्यां बीजद्वय स्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रींकारकं कंठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रींकारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रिय समूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ओम ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रींकारकं प्रतीच्यां बीजद्वय स्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रींकारकं कंठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रींकारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रिय समूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ओम ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रींकारकं प्रतीच्यां बीजद्वय स्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रींकारकं कंठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रींकारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रिय समूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः।
दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिश्च मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिश्च मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिश्च मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिश्च मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः।
दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजो सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमोहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजो सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमोहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रीङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वमुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजो सव्ये नशो मम। ह्रीङ्कारः हृदयं पातु ह्रीं अव्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके। कुर्चयुग्मं पातु पादो स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्विहिष्य मां पातु देवदत्तस्य भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षितु। महोग्रो मां सदा पातु ममेन्द्रियसमोहकम्। शिवो ममेन्द्रियार्थेषु रक्षे दक्षिणेष्वपि। महाकालः पश्चिमे व्यादक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। इति श्री महाकालकवचं सम्पूर्णम्।